ॐ श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो वैद्यो विद्या नारायणः परः विश्वन्नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद्विधिर्जातो जातो नारायणात् शिवः जातो नारायण